अथ चतुर्थोऽध्यायः श्री सद्गुरुर्वाच यथा सूर्योदयेनैव तमोकाठं विनश्यति तथा गुरोः प्रसादेन मायामोहो विनश्यति यथा चन्द्रोदयेनैव लोके तापो विनश्यति तथा संसारतापश्च शम्यत्याचार्यसन्निधौ क्षुदितानां यथा नञ्च तृषितानां यथामृतं तथा संसारिणां लोके सद्गुरोर्वचनं परं गुरोरनुग्रहेणैव ज्ञानं निःसंशयं भवेत् नानाशास्त्रविचारस्तु किं वृथा क्रियते नरैः सदाचार्यं समाश्रित्य दास्यं कुर्यात् दिने दिने गुह्यात् गुह्यतरं ज्ञानं स्वयमेव प्रकाशते ये क्षीरपानं विना वत्सः सस्यं च सलिलं विना न जीवति यथा नूनं तथा शिष्यो गुरुं विना एवं विचार्य बहुधा कबीरदासो महामतिः इयेष सहसा प्राप्तुम् आत्मनः सदृशं गुरुं यथा साक्षात् ईश्वरोऽपि कृष्णः सान्दीपनिं गतः गर्भश्रीमान् स्वयं ज्ञानी रामानन्दम् उपाययौ तमेव यवनं मत्वा तत्र त्या वैदिका जनाः न्यषेधंश मठद्वारे नानापरुषभाषणैः तथापि दूरतो विप्रान् प्रणम्य विहिताञ्जलिः प्रार्थयामास साकाङ्क्षं कबीरदासश्च भक्तिमान् कबीरदास उवाच भेदभावं विसृजैव यथा सूर्यः प्रकाशते तथा हि साधवो लोके समं कुर्वन्ति अनुग्रहं म्लेच्छोऽप्यहं रामभक्तो रामानन्दस्य दर्शनं कर्तुमिच्छामि सोत्कण्ठं मार्गं त्यजत वैदिकाः ब्रह्मणावूचुः स्वधर्मं पालय म्लेच्छाचार्यम् उपाश्रितः सम्प्राप्तुं वैष्णवीं दीक्षां नार्हसि त्वं सुदुर्मते रामानन्दो महात्मा क्वासि त्वं यवनोद्भवः युवयो सङ्गमो नूनं तमो भास्करसङ्गमः कबीरदास उवाच व्योम्निस्थिते भास्करेऽपि नूनं स्फुटति पद्मिनी आकाशस्थे शशङ्केऽपि चकोरो नन्दति स्वयं सुदूरस्थे वारिदेऽपि नृत्यत्यपि च बर्हिणः पातिव्रत्यं स्त्रियः पान्ति विदेशस्थेऽपि भर्तरे म्लेच्छोऽहं दूरतस्तिष्ठन् रामानन्दस्य सन्निधौ तत्कटाक्षप्रसादेन केवलं सुखमाप्नुयान् तस्मात् विज्ञापनं क्षिप्रं कुरुध्वं ब्राह्मणोत्तमाः यथा विभीषणं रामे वानराश्च विजिज्ञपन् ब्राह्मणावूचुः दर्शनेऽपि महत्पापं म्लेच्छानां पापजन्मनायां तस्मात् क्षिप्रं गच्छ गच्छ स्वगृहं यवनाधमा श्रीसद्गुरुरुवाच एवमुक्तः कबीरदासो नितरां दूनमानसः शुक्रोशबालवत्तत्र गुरुदर्शनलालसः आत्मानं गर्हयन्नेव पूजयन् ब्राह्मणानपि अदोषदर्शी पुण्यात्मा गङ्गातीरम् उपाययौ गङ्गासोपानमध्ये तु निद्राहारविवर्जितः अवाप महतीं चिन्तां गुरुदर्शनकातरः यामत्रये गते तत्र
निशायां यदि सत्तमः कर्तुं भागीरथे स्नानं रामानन्दसमागतः राघवेन्द्रस्य नामानि सुस्वरं कीर्तयन् यदि पादन्यासं जकारापि गङ्गासोपानपङ्क्तिषु यदृच्छया कबीर्दासः पादस्पर्शं गुरोरभि अवाप्य परमानन्दात् उदतिष्ठत् कृताञ्जलिः अहो भाग्यम् अहो भाग्यम् अहो भाग्यम् इति स्मरन् ननर्तज कबीर्दासः समवाप्तमनोरथः बाष्पाभिषिक्तनयनं पुलकङ्कितविग्रहं नृत्यन्तं च कबीरदासम् अपश्यत् यदि पुङ्गवः राघवस्य कृपापात्रं तं विज्ञाय महामतिः आश्लिष्य परमं हर्षम् अवाप स्वयमेव हि रामेति तारकं मन्त्रम् तस्य करुणपुडे स्वयं कृपया कीर्तयामास रामानन्दसताङ्गति स्वानाम् अतिक्रमं ज्ञात्वा कबीरदासे महात्मनि रामानन्दो महाज्ञानी पश्चात्तापयुतोऽभवद् तदा प्रभृति योगीन्द्रो जातिभेदं विहाय सः चकार वैष्णवी दीक्षां सर्वेषामपि सादरम् श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः जानकीकान्तस्मरणं जय जय राम राम इति श्री श्रीकृष्णप्रेमि महाप्रभुविरचितायां श्रीवैष्णवसंहितायां नवमभागे श्रीकबीरदासचरिते चतुर्थोऽध्यायः जय बोलो प्रेमिकेन्द्र सद्गुरुनाथ महाराज की जय।